ख्याचर्मः ॐ मन्दचाराय नमः ॐ प्रसन्नात्मने नमः ॐ नीलवर्णाय नमः ॐ छायाय नमः ॐ छायपुत्राय नमः ॐ भानवे नमः ॐ भानुपुत्राय नमः ॐ सर्वात्मने नमः ॐ विनायकने नमः ॐ पश्चिमदिग्भागे नमः ॐ निशागराय नमः ॐ दिवने नमः ॐ विमादगाय नमः ॐ सर्वात्मदात्रे नमः ॐ त्रिनेत्राय नमः ॐ सर्वदुःखाराय नमः ॐ सर्वदुःखघ्ने नमः ॐ विमादगाय नमः ॐ शान्ताय नमः ॐ दान्ताय नमः ॐ कैवल्यसुखदाय नमः ॐ सर्वात्मदात्रे नमः ॐ विमादगाय नमः ॐ त्रिनेत्राय नमः ॐ सर्वात्मने नमः ॐ अभीष्टबलप्रदाय नमः ॐ सर्वरोगहृदय नमः ॐ सर्वदृष्टिप्रदमनाय नमः ॐ जनार्दनाय नमः ॐ वेदभजाय नमः ॐ विमादगाय नमः ॐ शान्ताय नमः ॐ सर्वरिप्रियाय नमः ॐ नेत्राय नमः ॐ अभीष्टफलप्रदाय नमः ॐ योगनिधये नमः ॐ कृपानिधये नमः ॐ भक्तवत्सलाय नमो नमः। ॐ नीलाञ्जनसमाभासं रविपुत्रयमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनैश्वरम्। ॐ शं शनैश्चराय नमो नमः। ॐ नानाविधपत्रपुष्पाणि समर्पयामि। अर्धकायं महावीरं।